तस्याहं आवयोः पुत्र भविष्यति तस्याहं सोमशर्मा इति नाम करिष्यामि ततः स जानुचलन योग्य भविष्यति। एकदा सोमशर्मा मां दृष्ट्वा मत्समीपम् आगमिष्यति ततोऽहं कोपाविष्ट अभिधास्यामि भार्यां गृहान् बालकम् इति। सापि मम वचनं न श्रोष्यति। तावत्काले कञ्चन कुक्कुरः तत्र आगमिष्यति। सोमशर्मा तस्मात् भीत भविष्यति। ततो अहं समुत्थाय लघुडेन तं कुक्कुरं ताडयिष्यामि। एवं स्वप्नभग्न ध्यानस्थित स तथैव लघुडप्रहार अकरोत्। तेन लघुडप्रहारेण सक्तुपिष्टेन पूर्ण स घट भग्न अभवत्। स्वभावकृपन स पाण्डुरताम् अगच्छत्। अतः ब्रवीमि अनागतवती चिन्तां सम्भाव्यां करोति य स एव पाण्डुरशेते सोमशर्म पिता यथा। वाचन करूया आपण। वास्तु वास्तु आवयो पुत्र भविष्यति तस्याम सोम शर्मेति नाम करिष्यामि ततः स जानु चलन योग्य भविष्यति। एकदा सोमशर्मा माम दृष्ट्वा मत्समीपम् आगमिष्यति ततो अहं कोपाविष्ट अभिगधास्यामि भार्यां गृहां बालिकमिति। सा अपि मम वचनं न श्रोष्यति। तावत् कालेन कञ्चन कुक्कुरः तत्र आगमिष्यति। सोमशर्मा तस्मात् भीतः भविष्यति। ततो अहं समुत्थाय लघुडेन तं कुक्कुरं ताडयिष्यामि। एव स्वप्नमग्नं ध्यानस्थितः स तथैव लघुडप्रहारम् अकरोत्। तेन लघुडप्रहारेण शक्तुपिष्टेन पूर्णः सः घटः भग्नः अभवत्। स्वभावकृपन सः पाण्डुरताम् अगच्छत्। अतः ब्रवीमि अनागतवती चिन्तां साभ्यां करोति यः सः एव पाण्डुरः शेते सोमशर्म